नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद्वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः 17तमः श्लोकः अहमत्र पठामि। यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। अतः श्लोकस्य पदच्छेदः यः तु आत्मरतिः एव स्यात् आत्मतृप्तः च मानवः आत्मनि एव च सन्तुष्टः तस्य कार्यं न विद्यते। अनन्तरमस्य अन्वयः यः मानवः तु आत्मरतिः एव आत्मतृप्तः च आत्मनि एव च सन्तुष्टः स्यात् तस्य कार्यं न विद्यते। अतः परं श्लोकस्य सारांशश्च आध्यात्मिक अवस्थायां प्राप्तः यः ब्रह्मनिष्ठः नरः सः आत्मनि एव अभिलाषयुक्तः तृप्तः सन्तुष्टमानसश्च सन् कर्तव्यकर्तरूपेण एव प्रवर्तते। धन्यवादः।